विघ्नेश्वराय नमः। श्रीगणपतये नमः। गकारादि श्रीगणपते सहस्रनाम स्तोत्रम्। अथ ध्यानम्। ओंकार सन्निभमिवानमिन्दुभालम् मुक्ताग्रबिन्दुममलद्युतिमेकदन्तम् लम्बोदरं कलचतुर्भुजमादिदेवम् ध्यायेन्महागणपतिं मतिसिद्धिकान्तम् अथ स्तोत्रम्। ॐ गणेश्वरो गणाध्यक्षो गणाराध्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः गणमूर्तिर्गणपतिर्गणत्राता गणञ्जयः गणपूत गणक्रीडौ गणदेवो गणाधिपः गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधराट् गणराड गणगोप्ताथ गणाङ्गो गणदैवतम् गणबन्धुर्गणशूरद गणाधीश गणप्रथः गणप्रियसखः सस्वद गणप्रियसो भ्रत तथा गणप्रियरतो नित्यम् गणप्रीते व्यवरधनः गणमण्डलमध्यस्थो गणकेली परायणः गणाग्रणीर्गणेशानो गणगीतो गणोक्षयः गण्यो गणहितो गर्जद् गणसेनो गणोद्धतः गणभीते प्रमथनो गणभीत्यापहारकः गणनार्यो गणप्रौढो गणभरता गणप्रभुः गणसेनो गणचरो गणप्राज्ञो गणैकराट् गणाग्रयो गणनाम च गणपालन तत्परः गणजिद् गणगर्भस्थो गणप्रमणमानसः गणगर्भपरिहर्ता गणनमस्मृतः गणार्चिताङ्घ्रियुगलो गणरक्षणकृत सदा गणध्यातो गणगुरोर्गणप्रयण तत्परः गणपरित्राता गणाधेहरणोद्धुरः गणसेतर्गणनुतो गणकेतर्गणाग्रगः गणहेतर्गणग्राही गणानुग्रहकारकः गणानुग्रह भोर्गणागणवरप्रदः गणस्तुतो गणप्राणो गणसर्वस्वदायकः गणवल्लभमूर्तिस्य गणभूतिर्गणेष्टदः गणसौख्यप्रदाता च गणदुःखप्रणाशनः गणप्रथितनाम च गणाभीष्टकरः सदा गणमान्यो गणख्यातो गणवीतो गणकटः गणपालो गणभरो गणगौरवदायकः गणगर्जित सन्तुष्टो गणस्वच्छन्दकः सदा गणराजो गणस्प्रीतो गणाभयकरः क्षणात् गणमूर्धाभ्यसिक्तश्च गणसैन्यापुरःसरः गुणातीतो गुणमयो गुणत्रय विभागप्रत् गुणे गुणाकृतिधरो
गुणशाली गुणप्रियः गुणपूर्णो गुणाम्बोधिर्गुणभाग गुणदूरगः गुणवपुर्गौण शरीर गुणमण्डितः गुणस्रष्टा गुणेशानु गुणेशोऽथ गुणेश्वरः गुणस्रष्ट जगत्सङ्घो गुणसङ्घो गुणैकराट् गुणप्रभृष्टो गुणभूर्गुणी प्रतचराचरः गुणप्रमणसन्तुष्टो गुणहीनपराङ्गमुखः गुणैकभूर्गुणश्रेष्ठो गुणज्येष्ठो गुणप्रभुः गुणज्ञो गुणसम्पूज्यो गुणैकसदनं सदा गुणप्रणयवान् गुणप्रकृतिर्गुणभाजनम् गुणे प्रणतपादाब्जो गुणिगीतो गुणोज्ज्वलः गुणान् गुणसम्पन्नो गुणानन्दितमानसः गुणसञ्चारचतुरो गुणसञ्चयसुन्दरः गुणगौरो गुणाधारो गुणसंव्रतचेतनः गुणाकृतगुणवृनित्यम् गुणाग्रयो गुणपारदृक् गुणप्रचारे गुणयुग गुणविवेककृत् गुणाकरो गुणकरो गुणप्रमणभरधनः गुणगूढचरो गौण सर्वसंसारचेष्टितः गुणदक्षिणसौहार्दो गुणलक्षणतत्त्ववित् गुणहारे गुणकलो गुणसङ्घसखः सदा गुणसंस्कृतसंसारो गुणतत्त्वविवेचकः गुणगर्भधरो गौण सुखदुःखोदयो गुणः गुणाधीशो गुणलयो गुणवीक्षणलालसः गुणगौरवदाता च गुणदाता गुणप्रदः गुणकृतगुणसम्बन्धो गुणहृदगुणबन्धनः गुणयज्ञो गुणस्थायी गुणदायी गुणोत्कटः गुणचक्रधरो गुणावतारो गुणबान्धवः गुणबन्धोरगुणप्रज्ञो गुणप्राज्ञो गुणालयः गुणधाता गुणप्राणो गुणगोपो गुणाश्रयः गुणयायी गुणाधायी गुणपो गुणपालकः गुणाहृततनुर्गौणो गीर्माणो गुणगौरवः गुणवता पूजितपदो गुणवता प्रीतिदायकः गुणवदगीतकीर्तिश्च गुणवदबद्धसौहृदः गुणवद्वरदो नित्यम् गुणवतप्रतिपालकः गुणवदगुणसन्तुष्टो गुणवद्रचितस्तवः गुणवद्रक्षणपरो गुणवत्प्रणयप्रियः गुणवच्चक्रसञ्चारो गुणवत्कीर्तिवर्धनः गुणवद्गुणचित्तस्तु गुणवद्गुणरक्षकः गुणवत्पोषणकरो गुणवक्षत्रुसूदनः गुणवत्सिद्धिदाता च गुणवद्गौरवप्रदः गुणवत्प्रमणस्वान्तु गुणवद्गुणभूषण गुणत्वकुल विद्वेषे विनाशकरणक्षमः गुणे स्तुतगुणो गर्जत प्रलयाम्बुदनिःस्वनः गजो गजपतिर्गर्जत् गजयुद्धविशारदः गजास्यो गजकर्णोऽथ गजराजो गजाननः गजरूपधरो गर्जद गजयूथोद्धुरध्वनिः गजाधीशो गजाधारो गजासुरजयोद्धुरः
गजदन्तो गजवरो गजकुम्भो गजध्वनिः गजमायो गजमयो गजश्रीर्गजजगरजितः गजामयहरो नित्यं गजपुष्टिप्रदायकः गजोत्पत्तिर्गजत्राता गजहेतुर्गजाधिपः गजमुख्यो गजकुलप्रवरो गजदैत्यः गजाकेतुर्गजाध्यक्षो गजसेतुर्गजाकृतिः गजवन्द्यो गजप्राणो गजसेव्यो गजप्रभुः गजमत्तो गजेशानो गजेशो गजपुङ्गवः गजदन्तधरो गुञ्जन् मधुपो गजवेशव्रत गजक्षन्नो गजाग्रस्तु गजयाये गजाजयः गजराड गजयूथस्थो गजगञ्जकभञ्जकः गर्जितोज्झितदैत्यासुरगर्जित त्रातवृष्णपः गानज्ञो गानकुशलो गानतत्त्वविवेचकः गानश्लाघे गानरसो गानज्ञानपरायणः गानागमज्ञो गानाङ्गो गानप्रमणचेतनः गानप्रदगानचतुरो गानविद्याभिसारदः गानध्येयो गानगम्यो गानध्यानपरायणः गानभूर्गानशीलश्च गानशाली गतश्रमः गानविज्ञानसम्पन्नो गानश्रमणलालसः गानयत्तो गानमयो गानप्रणयवान सदा गानध्याता गानबुद्धिर्गानोत्सुकमनाः पुनः गानोत्सुको गानभूमिर्गानसीमा गुणोज्ज्वलः गानज्ञानवान् गानमानवान् गानपेशलः गानवत्प्रणयो गानसमुद्रो गानभूषणः गानसिन्धुर्गानपरो गानप्राणो गणाश्रयः गानैकभूर्गानहृष्टो गानचक्षुर्गणैकदृक् गानमत्तो गानरुचिर्गान वेदगानो वेदप्रियः गानान्तरात्मा गानाढ्यो गानं भ्राजत्सभाः सदा गानमायो गानधरो गानविद्या विशोधकः गानाहितज्ञो गानेन्द्रो गानलीनो गतिप्रियः गानाधीशो गानलयो गानाधरो गतीश्वरः गानवन्मानदो गान भूतिर्गानेकभूतिमान् गानतान ततो गान तान दान विमोहितः गुरोर्गुरुदरश्रवणेर्गुरु तत्त्वार्थदर्शनः गुरुस्तुतो गुरुगुणो गुरुमायो गुरुप्रियः गुरुकीर्तिर्गुरुभुजो गुरुवक्षा गुरुप्रभः गुरुलक्षणसम्पन्नो गुरुद्रोहपराङ्गमुखः गुरुविद्यो गुरुप्राणो गुरुबाहुबलोक्षरयः गुरुदैत्यप्राणहरो गुरुदैत्यापहारकः गुरुगरवहरो गुह्यप्रवरो गुरुदर्पः गुरुगौरवदायी च गुरुभिद्यपहारकः गुरुशुण्डो गुरुस्कन्धो गुरुजङ्घो गुरुप्रथः गुरुभालो गुरुगलो गुरुस्त्रीरगुरुगर्वनुत गुरुपीनांसो गुरुप्रणयलालसः गुरुमुख्यो गुरुकुलस्थायी गुरुगुणः सदा गुरुसंशयभेत्ता च गुरुमानप्रदायकः गुरुधर्मसदाराध्यो गुरुधर्मनिकेतनः गुरुदैत्याकुलक्षेत्रा
गुरुसंज्ञो गुरुद्युतिः गुरुधर्माग्रगण्योऽथ गुरुधर्मधुरन्धरः गरिष्ठो गुरुसन्तापशमनो गुरुपूजितः गुरुधर्मधरो गौर धर्माधारो गदापहः गुरुशास्त्रविचारज्ञो गुरुशास्त्रकृतोद्यमः गुरुशास्त्रार्थनिलयो गुरुशास्त्रालयः सदा गुरुमन्त्रो गुरुश्रेष्ठो गुरुमन्त्रफलप्रदः गुरु स्त्रीगमनोद्दामयप्रायश्चित्तनिवारकः गुरुसंसारसुखदो गुरुसंसारदुःखभित् गुरुश्लाघापरो गौर भानुखण्डावतंसभृत् गुरुप्रसन्नमूर्तिश्च गुरुशापविमोचकः गुरुकान्तिर्गुरुमयो गुरुशासनपालकः गुरुतन्त्रो गुरुप्रज्ञो गुरुभो गुरुदैवतं गुरुविक्रमसञ्चारो गुरुदृग गुरुविक्रमः गुरुक्रमो गुरुप्रेष्ठो गुरुपाखण्डखण्डकः गुरुगर्जितसम्पूर्ण ब्रह्माण्डो गुरुगर्जितः गुरुपुत्रप्रियसखो गुरुपुत्रभयापहः गुरुपुत्रपरित्राता गुरुपुत्रवरप्रदः गुरुपुत्रार्थसमनो गुरुपुत्राधिनाशनः गुरुपुत्रप्राणदाता गुरुभक्तिपरायणः गुरुविज्ञानविभवो गौरभानुवरप्रदः गौरभानुस्तुतो गौरभानुत्रासापहारकः गौरभानुप्रियो गौरभानुर्गौरववर्धनः गौरभानुपरित्राता गौरभानुसखः सदा गौरभानुप्रभुर्गौरभानुभीतिप्रणाशनः गौरी तेजः समत्पन्नो गौरी हृदयानन्दनः गौरी स्तनन्दयो गौरी मनोवाञ्छितसिद्धिकृत् गौरो गौरगुणो गौरप्रकाशो गौरभैरवः गौरीशनन्दनो गौरीप्रियपुत्रो गदाधरः गौरीवरप्रदो गौरीप्रणयो गौरसख्यविः गौरीगणेश्वरो गौरी प्रमणो गौरभावनः गौरात्मा गौरकीर्तिश्च गौरभावो गर्ष्ठदृक् गौतमो गौतमीनाथो गौतमी प्राणवल्लभः गौतमाभीष्टभरदो गौतमाभयदायकः गौतमा प्रणय गौतमाश्रमद्भक्तः गौतमी तीरसञ्चारी गौतमी तीर्थनायकः गौतमा पथपरिहरो गौतमाधिविनाशनः गोपतिर्गोधनो गोपो गोपालप्रियदर्शनः गोपालो गोगणाधीशो गोकस्मलनिवर्तकः गोसहस्रो गोपवरो गोपगोपीशुखावहः गोवर्धनो गोपगोपो गोपो गोकुलवर्धनः गोचरो गोचराध्यक्षो गोचरप्रीतिवृद्धिकृत् गोमी गोकष्टसन्त्राता गोसन्तापनिवर्तकः गोष्ठप्रियो गोष्ठमयो गोष्ठमया निवर्तकः गोलोको गोलको गोहृद् गोभर्ता गोसुखावहः गोधुग गोधुग्गप्रणिष्ठो गोदुग्धा गोमयप्रियः गोत्रं गोत्रपतिर्गोत्र प्रभुर्गोत्रभयापहः गोत्रवृद्धिकरो गोत्रप्रियो गोत्रार्तिनाशनः गोत्रोद्धारपरो गोत्र
प्रवरो गोत्रदैवतम् गोत्रविख्यातनाम च गोत्रे गोत्रप्रपालकः गोत्रसेतुर्गोत्र हेतुर्गोत्रहेतुर्गतक्वमः गोत्रत्राणकरो गोत्र पतिर्गोत्रे स पूजितः गोत्रभिद्भ्राता गोत्रभिदवरदायकः गोत्रभित्पूजितपदु गोत्रभिक्षत्रुशूदनः गोत्रभित्प्रीतिदो नित्यम् गोत्रभिद्गोत्रपालकः गोत्रभिद्गीतचरितु गोत्रभिद्राज्यरक्षकः गोत्रभिज्जयदायी च गोत्रभित्प्रणयः सदा गोत्रभिद्दयसंह्येता गोत्रभिन्मानदायकः गोत्रभिद्योपनपरो गोत्रभित्सैन्यनायकः गोत्राधिपप्रियो गोत्र पुत्रे पुत्रो गिरिप्रियः ग्रन्थज्ञो ग्रन्थकृतग्रन्थ ग्रन्थी भिदग्रन्थविगणः ग्रन्थादिभिर्ग्रन्थसञ्चारो ग्रन्थश्रवणलोलुपः ग्रन्थाधीनप्रियो ग्रन्थप्रियो ग्रन्थार्थतत्त्ववित् ग्रन्थसंशयसंक्षेदी ग्रन्थवक्ता ग्रहाग्रणिः ग्रन्थगीतगुणो ग्रन्थ गीतो ग्रन्थादिपूजितः ग्रन्थारम्भस्तुतो ग्रन्थ ग्राही ग्रन्थार्थपारदृक् ग्रन्थदृग्ग्रन्थविज्ञान ग्रन्थसन्दर्भशोधकः ग्रन्थकृतपूजितो ग्रन्थ करो ग्रन्थपरायणः ग्रन्थपारायणपरो ग्रन्थसन्देहभञ्जकः ग्रन्थकृद्वरदाता च ग्रन्थकृद्वन्दितः सदा ग्रन्थानुरक्तो ग्रन्थज्ञो ग्रन्थानुग्रहदायकः ग्रन्थान्तरात्मा ग्रन्थार्थपण्डितो ग्रन्थसौहृदः ग्रन्थपारङ्गमो ग्रन्थ गुणविद् ग्रन्थविग्रहः ग्रन्थसेतुर्ग्रन्थेतुर्ग्रन्थकेतुर्ग्रहाग्रगः ग्रन्थपूज्यो ग्रन्थगीयो ग्रन्थग्रथन्लालसः ग्रन्थभूमिर्ग्रहश्रेष्ठो ग्रहकेतुर्ग्रहश्रयः ग्रन्थकारो ग्रन्थकारमान्यो ग्रन्थप्रसारकः ग्रन्थश्रमज्ञो ग्रन्थाङ्गो ग्रन्थभ्रमनिवारकः ग्रन्थप्रमणसर्वाङ्गो ग्रन्थप्रणयात्तपरः गीतं गीतगुणो गीत कीर्तेर्गीतविशारदः गीतस्फीतयसा गीतप्रणयो गीतचञ्चुरः गीतप्रसन्नो गीतात्मा गीतलोलो गतस्पृहः गीताश्रयो गीतमयो गीततत्त्वार्थकोविदः गीतसंशयसङ्क्षिप्ता गीतसङ्गीतशासनः गीतार्थज्ञो गीततत्त्वो गीतातत्त्वं गताश्रयः गीतासारोऽथ गीताकृद्गीताकृद्विघ्नासनः गीतासक्तो गीतलीनो गीताविगतसंस्वरः गीतैकदृग्गीत भूतिर्गीतप्रीतो गतालसः गीतवाद्यापटुर्गीत प्रभुर्गीतार्थतत्त्ववित् गीता गीतविवेकज्ञो गीताप्रमणचेतनः गतभिर्गतविद्वेषो गतसंसारबन्धनः गतमायो गतत्रासो गतदुःखो गतज्वरः गतासौहृद्गताज्ञानो गतदुष्टाशयो गतः गतातिर्गतसङ्कल्पो गतदुष्टविचेष्टितः गताहङ्कारसञ्चारो
गतदर्पो गताहितः गतविघ्नो गतभयो गतनिवारकः गतव्यथो गतापायो गतदोषो गतेः पराः गतसर्वविकारोऽथ गतगञ्जितकुञ्जरः गतकम्पितभूपृष्ठो गतरोग गतकलमसः गतदैन्यो गतस्तैन्यो गतमानो गताश्रमः गतक्रोधो गतग्लानिर्गतम्लानो गतभ्रमः गताभावो गतभवो गततत्त्वार्थसंशयः गयासुरशिरक्षेत्रा गयासुरवरप्रदः गयावासो गयानाथो गयावासी नमस्कृतः गयातीर्थफलाध्यक्षो गयायात्राफलप्रदः गयामयो गयाक्षेत्रं गयाक्षेत्रनिवासकृत् गयावासी स्तुतो गायन् मधुव्रतलसत्पटः गायको गायकवरो गायकेष्टफलप्रदः गायकप्रणयी गाता गायकाभयदायकः गायकप्रमणस्वान्तु गायकाः प्रथमः सदा गायकोद्गीतसम्प्रेतो गायकोत्कटविघ्नः गानगेयो गायकेषु गायकान्तरसञ्चरः गायकप्रियदः सस्वद गायकाधीनविग्रहः गेयो गेयगुणो गेयचरितो गेयतत्त्ववित् गायकत्रासः ग्रन्थो ग्रन्थतत्त्वविवेचकः गाढानुरागो गाढाङ्गो गाढागङ्गाजलोन्महम् गाढावगाढजलधेर्गाढप्रज्ञो गतामयः गाढप्रत्यर्थिसंज्ञोऽथ गाढानुग्रहततपरः गाढश्लेषरसाविज्ञो गाढनिर्वृत्तिसाधकः गङ्गाधरेष्टवरदो गङ्गाधरभयापहः गङ्गाधरगुरोर्गङ्गाधरध्यातपदः सदा गङ्गाधरस्तुतो गङ्गाधराराध्यो गतसमयः गङ्गाधरप्रियो गङ्गाधरो गङ्गाम्बुसुन्दरः गङ्गाजलरसस्वाद चतुरो गाङ्गतीरयः गङ्गाजलप्रणयवान् गङ्गातीरविहारकृत् गङ्गाप्रियो गाङ्गजलावगाहनपरः सदा गन्धमादन संवासो गन्धमादनकीलकृत् गन्धानुलिप्तसर्वाङ्गो गन्धलुब्धमधुव्रतः गन्धो गन्धर्वराजोऽथ गन्धर्वप्रियकृतसदा गन्धर्वविद्यातत्त्वज्ञो गन्धर्वप्रीतिवर्धनः गकारवीजनिलयो गकारो गर्वी गर्वनुत गन्धर्वगणसंसेव्यो गन्धर्ववरदायकः गन्धर्वो गन्धमातङ्गो गन्धर्वकुलदैवतं गन्धर्वगर्वसङ्क्षिप्ता गन्धर्ववरदर्पः गन्धर्वप्रमणस्वान्तु गन्धर्वगणसंस्तुतः गन्धर्वार्चितपादाब्जु गन्धर्वभयहारकः गन्धर्वाभयदः सस्वद गन्धर्वप्रतिपालकः गन्धर्वगीतचरितो गन्धर्वप्रणयोत्सुकः गन्धर्वगानश्रवणप्रणयी गर्वभञ्जनः गन्धर्वत्राणसन्नद्धो गन्धर्वसमरक्षमः गन्धर्वस्त्रीभिराराध्यो गानं गानपुटः सदा गक्षो गक्षपतिर्गक्षनायको गक्षगर्वः गक्षराजोऽथ गक्षेषु गक्षराजनमस्मृतः गक्षप्रियो गक्षगुरुर्गक्षत्राणकृतोद्यमः
गक्ष प्रभुर्गक्षचरो गक्ष प्रियकृतोद्यमः गक्ष गीतगुणो गक्ष मर्यादा प्रतिपालकः गक्ष धाता गक्ष भरता गक्ष वन्द्यो गुरोर्गुरुः गृत्सो गृत्समदो गृत्समदाभीष्ट वरप्रदः गीर्वाण गीतचरितो गीर्वाण गणसेवितः गीर्वाण भरदातच गीर्वाण भयनासकृत् गीर्वाण गुणसंयुतो गीर्वाणारातिशूदनः गीर्वाण धाम गीर्वाण गोप्ता गीर्वाण गर्भवत् गीर्वाणार्तिहरो नित्यं गीर्वाण वरदायकः गीर्वाण शरणं गीतनाम गीर्वाण सुन्दरः गीर्वाण प्राणदुगन्ता गीर्वाणानीकरक्षकः गुहेहा पूरको गन्धमत्तो गीर्वाण पुष्टिदः गीर्वाण प्रयुक्त्राता गीतगोत्रो गताहितः गीर्वाण सेवितपदो गीर्वाण प्रथितो गलात् गीर्वाण गोत्रप्रवरु गीर्वाण फलदायकः गीर्वाण प्रियकर्तच गीर्वाणागम सारवित् गीर्वाणागम सम्पत्तिर्गीर्वाण व्यसनापहः गीर्वाण प्रणयो गीतग्रहणोत्सुकमानसः गीर्वाण भ्रमसंहिता गीर्वाण गुरुपूजितः ग्रहो ग्रहपतिर्व्याहु ग्रहपीडा प्रणासनः ग्रहस्तुतो ग्रहाध्यक्षु ग्रहेशो ग्रहदैवतं ग्रहकृद् ग्रहभरतच ग्रहेशानो ग्रहेश्वरः ग्रहाराध्यो ग्रहत्राता ग्रहगोप्ता ग्रहोत्पटः ग्रहगीतगुणो ग्रन्थप्रणीता ग्रहवन्दितः गवे गवेश्वरो गरवे गरविष्ठो गरवे गरवः गवां प्रियो गवां नाथो गवेशानो गवां पदे गव्याप्रियो गवां गोप्ता गवे सम्पत्तिसाधकः गवे रक्षणसन्नद्धो गवां भयहरः क्षणात् गवे गर्वहरो गोदो गोप्रदो गोजयप्रदः गजायुतबलो गण्ड गुञ्जन्मत्तमधुव्रतः गण्ड अस्थल लसद्दान्नामिलन्मत्तालिमण्डितः गुडो गुडप्रियो गण्ड गलद्दानु गुडासनः गुडाकेश गुडाकेश सहायो गुडलड्डुभुक् गुड भुग्गुड भुग्गण्यो गुडाकेशवरप्रदः गुडाकेशार्चितपदो गुडाकेश सखः सदा गदाधरार्चितपदो गदाधरवरप्रदः गदायुधो गदापाणिर्गदायुद्धा विशारदः गदः गददर्पघ्नो गदगरवप्रणासनः गदग्रस्तपरित्राता गदाडम्बरखण्डकः गुहो गुहाग्रजो गुप्तो गुहासायी गुहाशयः गुहो प्रीतिकरो गूढो गूढगुल्फो गुणैकदृक् गीर्गेस्पतेर्गिरिसानो गीर्देवे गीतसद्गुणः गीर्देवो गीस्त्रियो गीर्भूर्गीरात्मा गीस्त्रियशङ्करः गीर्भूमिर्गीरसज्ञोत गीः प्रसन्नो गिरीश्वरः गिरिसजो गिरौसायी गिरिराजसुखावहः गिरिराजार्चितपदो गिरिराजनमस्कृतः गिरिराजगुहाविष्णु गिरिराजाभयप्रदः गिरिराजेष्टभरदो गिरिराजप्रपालकः गिरिराजसुतासूनोर्गिरिराज जयप्रदः गिरिव्रजवनस्थायी
गिरिव्रजचरः सदा गर्गो गर्गप्रियो गर्गदेवो गर्ग नमस्कृतः गर्गभीतिहरो गर्गवरदो गर्गसंस्तुतः गर्गगीतप्रसन्नात्मा गर्गानन्दकरः सदा गर्गप्रियो गर्गमानप्रदो गर्गारिभञ्जकः गर्गवर्गपरित्राता गर्गसिद्धिप्रदायकः गर्गग्लानिहरो गर्ग भ्रमो हृदगर्गसङ्गतः गर्गचार्यो गर्गमुनेर्गर्गसम्मानभाजनः गम्भीरो गणितप्रज्ञो गणितागमसारवित् गणको गणकश्लाघ्यो गणकप्रणयोत्सुकः गणकप्रमणस्वान्तो गणितो गणितागमः गद्यं गद्यमयो गद्यापद्याभिद्याभिसारदः गललग्नमहानागो गलदर्चिर्गलन्मदः गलत्कुष्ठीव्यथाहन्ता गलत्कुष्ठीशुखप्रदः गम्भीरनाभिर्गम्भीरस्वरो गम्भीरलोचनः गम्भीरगुणसम्पन्नो गम्भीरगतिशोभनः गर्भप्रदो गर्भरूपो गर्भापदविनिवारकः गर्भागमनसंनासो गर्भधो गर्भसूकनुत् गर्भत्राता गर्भगोप्ता गर्भपुष्टिकरः सदा गर्भाश्रयो गर्भमयो गर्भामयनिवारकः गर्भाधारो गर्भधरो गर्भसन्तोषसाधकः गर्भगौरवसन्धानसाधनं गर्भवरगहृत गरीयान गर्भनुद गर्भमरदी गर्दमर्दकः गर्सन्ताप समनु गुरुराज्यसुखप्रदः गुरुराज्यसुखप्रदः श्रीफलश्रुतिः नाम्नं सहस्रमुदितं महद् गणपतिवृदं गकारादिजगद्वन्द्यं गोपनीयं प्रयतनतः या इदं प्रयतः प्रातस्त्रीसन्ध्यं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा पुत्रार्थी लभते पुत्रान् धनार्थी लभते धनं विद्यार्थी लभते विद्यां सत्यं सत्यं न संशयः भूर्जत्वचि समालिख्य कुङ्कुमेन समाहितः चतुर्थ्यां भौमवारेच चन्द्रसूर्योपरागके पूजयित्वा गणाधीशं यथोक्तविधिना पुरा पूजयेद यो यथाशक्त्या जुहुयाच्च समीदलैः गुरुं सम्पूज्य वस्त्राद्यैः कृत्वा चापि प्रदक्षिणाम् धारयेद यः प्रयत्नेन स साक्षाद् गणनायकः सुराश्चासुरवर्याश्च पिशाचाः किन्नरूरगाः प्रणमन्ते सदा तं वै दृष्ट्वा विस्मितमानसाः राजा सपदि वस्यतः स्यात् कामिन्यस्तदवसे स्थिराः तस्या वंशे स्थिरा लक्ष्मीः कदापि न विमुञ्चति निष्कामो यः पठेते तत् गणेश्वरपरायणः स प्रतिष्ठां परं प्राप्य निजलोकमवाप्नुयात् इदं ते कीर्तितं नाम्नां सहस्रं देवी पावनं नदीयं कृपणायाथ सठाय गुरुविद्विषे दत्वा च भ्रंशमाप्नोति देवतायाः प्रकोपतः इति श्रुत्वा महादेवी तदा विस्मितमानसा पूजयामास विधिवद् गणेश्वरपदद्वयम्
गणेश्वरपदद्वयम्। अथ श्रीशत्यकामः श्रीरुद्रयामले महागुप्तसारे शिव पार्वती संवादे गकारादि श्रीगणपति सहस्रनाम स्तोत्रम्।